श्रीलक्ष्मीनृसिंहस्तोत्तरशतनामस्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः, उग्रसिंहो महादेवः, स्तम्भजश्चोग्रलोचनः, रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः। हरिः कोलाहलश्चक्री विजयो जयवर्धनः। पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः। ज्वलन्मुखोज्ज्वालमाली महाज्वालो महाप्रभुः। निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः। महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः। हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः। गुडभद्रो महाभद्रो बलभद्रः सुभद्रकः। करालो विकरालश्च विकर्ता सर्वकर्त्रिकः। शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः। भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः। अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः। विश्वम्भरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः। अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः। सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः। वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः। सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः। सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः। वैशाखशुक्लभूतोत्थः शरणागतवत्सलः। उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः। वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः। श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः। जगत्पालो जगन्नाथो महाकायो द्विरूपभृत्। परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी। परतत्त्वं परं धाम सच्चिदानन्दविग्रहः। लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः। इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतम्। त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः। उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः। रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः। हरिः कोलाहलश्चक्री विजयो जयवर्धनः। पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः। ज्वलन्मुखोज्ज्वालमाली महाज्वालो महाप्रभुः। निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः।
महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतं त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यः श्रीविष्णुः पुरुषोत्तमः
अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च
भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् नारसिंहो महासिंहो
दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतं त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी
दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतं त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः
सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः
जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः
रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखोज्ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुडभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखोज्ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुडभद्रो महाभद्रो बलभद्रः सुभद्रकः
करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः
सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी
परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुडभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः
पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रिकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् इति श्री नृसिंहपूजाकल्पे लक्ष्मीनृसिंह-अष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्।